ॐ मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्जयमिमन्तनो त्वरिष्ठं जयगुं समिमन्तधातु विश्वे देवास इह मादयन्ताम् ॐ प्रतिष्ठा ॐ हृदयाय नमः ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुभासम्मा जह्वा इव प्रभया मुज्जिहानाः प्रभानवः शिश्रतेना कमच्छ शीर्षे स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं सम्राज्यमतिथिं जनानामासन्नापात्रं जनयन्त देवाः शिखायैव षट् ॐ मर्माणि ते वर्मणा चादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु कवचाय ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमति सम्पदत्रैर्द्याव भूमि जनयन् देव एकः नेत्रत्रयाय वौषट् ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अस्वे कुलीरिखः मानो वीरानुरभामिनो बधिर्रेहविगमन्तः सदमित्वा हवामहे अस्त्राय फट ध्याये नित्यं महेशं रजतगिरिनिभां चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर हर महादेव। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्तृष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा चतुपदा स्त्रिपदा खट्पदाः विच्छन्दा सच्छन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्थामनुदिश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन्ना जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिखिनो जे कृणवन्ति विदधे कुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविकृत्परिगृहीतममृतेन सर्वं येन यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्द्रिचः सामजर्युगे यस्मिन् प्रतिष्ठिता रथना भाविवाराः
यस्मिश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयतेभिः सुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरं जभिष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातस्तभूमिगुं सर्वत्र स्मृतवात्यधिष्ठद्दशाङ्गुलं मा पुरुष एवेदगुं सर्वं जदभूतं जच्च भाव्यं मा उतामृतत्वस्येषानो जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत् पुरुषः पादोश्चेह भवत्पुनः ततो विघ्वं विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिचत पश्चात् भूमिमतो पुरः तस्माद् सर्वभूतः सम्मृगं मृगदाज्यं पशुस्तासगरे वायव्यानारण्या ग्राम्याश्च जे तस्माद्या सर्वभूतरिजः सामानि जजिरे छन्दांसि जजिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो अजजिरे तस्माज्जाता अजावयः तञ्जयं बर्हि कृपौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयसजे जत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जदवैश्यः पदव्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पदव्यां भूर्दिशः श्रोत्र तथा लोकान् अकल्पयन् चत्पुरुषेण हविखा देवाज्यमतन्वत वसन्तोष्यासीदाज्यङ्ग्रीक्मइद्मः सर्दविः सप्तास्यासन् परिधयश्रीः सप्तसमिधः कृताः देवाजद्यन्तन्वाना अवदनन् पुरुषं पशुं मा जज्येन जज्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदधद्रूपमेति तन्मत्स्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधाभिजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पुण्या बहोरात्रि पार्श्वे नक्षत्राणि रूपमस्ति नव्यात्तं इष्णान्निघाण मुम्बैखाण सर्वलोकं मयिखाण हरिः ॐ आसुः शिशानो वृकभो न भीमो घनाघनः चोभनश्चर्घनीनां सङ्गन्दनो निमिष एकवीरः शतगुंसेना अजयशाकमिन्द्रः सङ्गन्दनेन निमिष
इखेन विष्णुना चित्कारेण दुच्यवनेन विष्णुना तदिन्द्रेण जयत तत्साधुवं जुधो नर इकुहस्तेन विष्णुना स इकुहस्तैः सनिखङ्गिभिर्वसि सगुंसष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहु सद्भिर्धन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्राम् अपबाधमानः प्रभञ्जन् सेनाः प्रमिणो जुधा जयन्नस्माकमेद्य वितारथानां बलवीयायस्थवीरः प्रवीरः सस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाचैत्रमिन्द्ररथमातिष्ठगोभित गोत्रभिदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः पृतनाकाडयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पति दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्ति नामरुतो जन्खग्रह्मा इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुतागुं सर्द उग्रह्मा महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्तात उदरिखयमघवन्ना युधानुसत्वनां मामकानां मनागुंसि उद्वित्रान् वाजिनानुद्रतानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते कुद्वजे कुस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेव अवताहवेखु अमेकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानप्वे परेहि अभिप्रेहि निर्दहर्षु शोकैरन्देन मित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छा मित्रान् प्रपद्यस्व मामेकाङ्कञ्चनोचिखः प्रेता जयता नर इन्द्रो वः शर्मजुच्छतु उग्रा वः सन्तु बाहवो नादिज्ञा यथा सथा असौ जासेना मरुतः परेखामव्यैति न ओजसा स्पदमाना ताङ्गुहत तमसा पभृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मजुच्छतु विश्वाहा शर्मजुच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेव मदन्तु हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधद्यपतावविहृतं वातजूतो जो अविरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरन्यन्तं जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजयगुं समञ्जाते तं प्रत्नधायं वेनश्चितरं देवानां तं प्रत्नधा पूर्वधा विश्वते मथा ज्येष्ठतातिं वरेकदगुं स्वर्विदं प्रतीचीनं वृजनन्दो हसे धुनिमासुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्वा ज्योतिर्जरायुर्रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्
तन्न विपरामतिभिरिहन्ति चित्रं देवानामुदगादनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आनयिडाभिर्विदते सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदपि पृथिवे मणिका जगच्च विद्रहन्नुदगा अभिसूर्या सर्वन्तरिन्द्रते वसि तारणिर्विश्वदर्शतो ज्योतिकृतसि सूर्या विश्वमाभासिरोचनं मात सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार जदेदयुक्तः हरितः सदस्तादात्रात्रि वासस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्ते अनन्तमन्यदृशदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति असि सूर्यवरादित्यमः असि महस्ते सतो महिमापनस्य तेधा देवमः असि सूर्यस्रवसा महा असि सत्रा देवमः असि मन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अधिया देवा उदिता सूर्यस्य निरगुंहसः पिप्रिता निरवध्यात तन्नो मित्रो वरुणो मा महन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामि गुङ्गिरिसन्तस्ते दिवर्गस्तवे शिवाङ्गिरित्रतां कुरुमाहि गुंसीः पुरुखं जगता शिवेन वचसा त्वां गिरिसा च वदामसि जतानः सर्वमि जगदक्ष्मगुं सुमना असता अधियवोच्चदधिवक्ता प्रथमो दैव्योऽभिघक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्यो दराचिः परासुव असौजसाम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड इमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अधिस्रन्नुदहार्जः सदिष्टो मीडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोर्राज्ञोर्ज्याम्माजाश्च ते हस्त इखवः पराता भगवो वव वियन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गदिः जाते हेतिर्मे दुष्टमहते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुजा परिते धन्वनु हेतिरस्मान् वृणतु विश्वतः अथो जय खुदिस्तवारे अस्मन्निधेहितं मा अवतत्य धनुष्वगुं सहस्राक्षसते खुदे निषेज सल्याना मुखा शिवो नः सुमना भवन् नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अभकं मान उच्चन्तमुतमान उच्चितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखा मानस्तो केतनये मान आयुखि मानो गोकुमानो अश्वे कुरीरिखा मानो
वीरान् रुद्रभामिनो बधिर्देहविगमन्तः सदवित्वा हवामहे नमो हिरण्यबाहवे सेनान्येधिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्विञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताहिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्किताय खदीनां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमः उच्चैर्घोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इकुदिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो शिवभ्यो नक्तञ्चरभ्यो विकृन्तानां पतये नमः नमः उष्णे गिणे गिरिचराय कुरुञ्चानां पतये नमो नमः इकुमभ्यो धन्वाय वृषभो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयच्छद्भ्यो सद्वृषभो नमो नमो विसृजद्भ्यो विद्यद्वृषभो नमो नमः स्वपद्भ्यो जागृद्वृषभो नमो नमः शयानेभ्यः आसीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्वृषभो नमो नमः सभाभ्यः सभापतिवृषभो नमो नमो स्वेभ्यो स्वपतिवृषभो नमो नमः आव्याधिनेभ्यो विविधयन्तिवृषभो नमो नमः उग्नादस्त्रिगुंहतिवृषभो नमो नमो गणेभ्यो गणपतिवृषभो नमो नमो भ्रातेभ्यो भ्रातपतिवृषभो नमो नमो गृत्सेभ्यो गृत्सपतिवृषभो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथयो अरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्गृहेतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्चवो नमो नमः स्वनिभ्यो मृगयोभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च कुमते च नमो हृष्वाय च वामनाय च नमो ब्रियते च वरिखीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः सीभ्याय च सीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो जघन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्य
अन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुर्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः पुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वक्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो विक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीत्याय च कुल्याय च नमः सक्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किदुंसिलाय च क्षयणाय च नमः कपदिने च पुलस्तये च नमः हिरण्याय च प्रपद्याय च नमो विजयाय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय च निवेक्प्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्भ्यो धनुकृद्भ्यो नमो नमो वः किरीकेभ्यो देवानागुंकृतेभ्यो नमो विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमः निरतेभ्यः द्रापे अंतसस्पदे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्मानुरोमोचन किञ्चन ममत इमा रुद्राय तवसे कपर्दिने चयद्वीराय प्रभरामहे मतिः जता समसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मिडजीवसे परिणो रुद्रस्य हेतिर्विणक्तु परित्वेकस्य दुर्मतिरगायोः अवस्थिरा मघवद्वस्तनुकमेढ्वस्तोकाय तनयाय मृदा मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदा गहि विकृद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहे तयोन्यस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां ते सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिक्षे भवा अधिते सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठा दिवगुं रुद्रा उपसिताः ते सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वा अधः क्षमाचराः ते सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशग्विञ्जरा नीलग्रीवा विलोहिताः ते सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासाः कपर्दिनः ते सहस्रयोजने वधन्वानि तन्मसि जे पदां पतिरक्षय ऐलभृदा आयुर्जुधाः ते सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः ते सहस्रयोजने
जने वधन्वानि तन्मसि जेने कुव्यन्ति पात्रे कुपिबतो जनान्न ते खागुंसहस्रयो जने वधन्वानि तन्मसि जयेतावन्तस्य भूयागुंसस्य दिशो रुद्राभितस्थिरे ते खागुंसहस्रयो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे काम्बरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्विग्मोजशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे काम्वातरिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्विग्मोजशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे घामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मोजशनो द्वेष्टितमेघाञ्जं मे दद्मः हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु कुविव्रतः प्रजावन्तः सचे महि एकते रुद्रभागः सस्वस्राम्बिकया तञ्जुकसुस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधिमहजवदेवन्त्यम्बकं जथानो वस्य संस्कर्द्यथानः श्रेयसस्कर्द्यथानो व्यवसाय यात भेखजमसि भेखज